अथ श्री हनुमान् स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तकुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तकुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तकुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं। सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्।